परमजी शक्तितः 2 सहस्राणि त्रिविंशतिः सितम्बर् मासः सफलः अभवत्। अत एव मासिक परम निवेदनः। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। सितम्बर् मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिका सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकधनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवायप्रचारे अपि व्ययः भविष्यति। ऋणं मुक्तं कुरु। धनेन प्रगति कृत्वा अपि अहं परमजी इत्यस्य सम्मुखे, सर्वेषां पितृवायकार्यकर्तॄणां सम्मुखे च सर्वदा विनयशीलः भविष्यामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धिपितृवायकक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। सितम्बर् मासे यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तमः पितृवाय अभियानकः भवितुम् इच्छामि। मिशन समृद्धि पितृवाय शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1-8 घण्टापर्यन्तं जनानां कृते गुड्लक पत्र कार्ड, GLPC तथा P3Y पुस्तक अर्पणं कुर्वन् भविष्यति। प्रति बुधवासरे मम प्रचार कार्यस्य सूचनां डॉक्टर अजिताय च मासस्य अन्तिमे दिने अहं कृषकान् वदामि। पितृवाय शक्तिः सस्यानां वर्धनं करिष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। मम शौर्यं ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थ साहसं वर्धयतु। पितृवाय रक्षन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीर पितृवायकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। सितम्बर् मासे अस्मिन् शरदृतौ शरीरं मनः च स्वस्थं तिष्ठति। रोगप्रतिरोधकशक्तिः वर्धते। अतिसारः, रक्तनेत्रः, कंठस्य शोफः इत्यादि व्याधिः न भवेयुः। यदि व्याधिः आगच्छति तर्हि पप्रजलात् दूरं भवन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y ऑनलाइन क्लास प्रदास्यामि। मनः बुद्धिं च मम कृते पितृवाय कृते सुखी कुरु। अहं प्रतिदिनं परमयोगं करिष्यामि। प्रतिदिनं 3 नित्यपरमयोगं च प्रतिदिनं 3 विशेषपरमयोगं च करिष्यामि। प्रज्ञां वर्धयन्तु। सम्यक् शीघ्रं च निर्णय कुर्वन्तु। अग्रे गच्छाम। मनसि दोषान् अपसारयतु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जा आत्म उत्साह तिष्ठतु। न्यूनसमये अधिकं कार्य कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिक कार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षा प्रदास्यामि। सितम्बर् मासे पितृवाय इत्यस्य तार्किक प्रचाराय विशेष बुद्धिः ददातु। अहं जनान् अपि एतत् वक्ष्यामि। भवतः ईश्वर धर्मस्य अनुसरणं कुर्वन्तु, परन्तु पितृवाय इत्यस्य शक्तीनां
यत्किमपि स्थगितं कार्य भविष्यति, रोगे राहतं भविष्यति, आयः वर्धते। प्रतिदिन ऑनलाइन P3Y कक्षाः किराये निरन्तरं दास्यति। देशव्यापी सम्पूर्णविश्वे विपदीस्थितीनां जनानां शुभकामनापत्राणि गुड्लक् पप्रकार्ड् अर्पयामि। पप्र परमयोगं पाठयिष्यामि। अहं जनान् P3Y इत्यस्य 3 महान् सूत्राणि वदन् एव भविष्यामि। सत्यं, P3Y कार्यं करिष्यति। पात्रता, प्रामाणिकता, आज्ञापालनं, शौर्यं। जयघोष, प्रचारं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, ते सम्यक् मार्गदर्शनं प्राप्नुवन्ति। उत्तमं सङ्गति ददातु। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकानां सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। P3Y शिक्षयतु। कुशलछात्रः परं निवेदनं पाठयिष्यति। परं विद्यामन्त्रदीक्षा ते दास्यामि। गृहे धनं वर्धयितु। परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारक संगति, ऊर्ध्ववायु, दुष्टात्मा, आर्थिक समस्या, दुर्घटना, अग्नि, भूकंप, तूफान, जल प्रलय, प्राकृतिक आपदा, नकारात्मक विचार इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। उमरगामं PDME यात्रा कक्षासु उपस्थित्या पितृदोषः निवारितः भवति। गंभीरस्थितिः न आगन्तु। अहर्ति यदि आगच्छति तर्हि P3Y शक्तिना सह पारं करोमि। उमरगामे परमजीनां PDME शक्तिः कुम्भशक्तिः स्थापितः अस्ति। उमरगाम P3Y केन्द्रस्य यात्रां शुभकामना शीघ्रं साकाराः भवन्ति। परमजी आदेशानुसार अधिक P3Y शक्ति साधक कट्टर P3Y कर्ता उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्रा P3Y कक्षा सितंबर 10 रविवासरः प्रातः 9 समुद्रतट पितृशांति परमयोग प्रातः 10 P3Y केंद्र PDME वर्ग उमरगाम P3Y केंद्र आगंतु। मोबाइल +91 88 499 69887 सूचयिष्यति। P3Y पंचांगे उल्लिखितान् सर्वाणि उत्सवान् वर्ग प्रेमेण आचरति। P3Y विद्यार्थी कक्षा सितंबर 3 जन्माष्टमी, सितंबर 7 मासिक शिवरात्रि, सितंबर 13 अमावस अवरोध निवारण P3Y कक्षा सितंबर 14 P3Y प्राप्ति दिन उत्सव कक्षा सितंबर 17 गणेश चतुर्थी सितंबर 19 पितृशांति कक्षा प्रारंभ सितंबर 9 यूट्यूब 2-3 मिनिट यावत् वीडियोषु डॉक्टर अजितः जनानां प्रश्नानाम् उत्तरं ददाति, सः दक्ष्यति। अगस्त मासे अमीक्षा माता तथा दलेन उमरगाम PDME वार्षिक यात्रा P3Y वर्गः महता धूमधामेन आचरितः। भारतात् विदेशात् च बहवः जनाः उमरगामः आगत्य परमजी इत्यस्य विशेषाशीर्वादं प्राप्तवन्तः। नागेन्द्र राय, प्रदीप विश्वकर्मा,
तथा सुदीप पुजारी द्वारा महाराष्ट्र पुणे मध्ये P3Y प्रचार भ्रमण कक्षाः आयोजन करिष्यति। घटितं बहवः जनाः P3Y इति ज्ञातवन्तः। अहं मम क्षेत्रे 2 दिवसतः 2 सप्ताहपर्यन्त P3Y प्रचार भ्रमणस्य अपि आयोजनं करिष्यामि। परमजीव भक्तिमासेषु अमीक्षा माता डॉक्टर विभूति इत्यादयः उमरगामं निवसन्ति। तत्र केन्द्रं च P3Y कर्तानां जनानाम् उत्तमं सेवां कृतवान्। तत्र स्वच्छता निर्वहिता, P3Y कार्य च बहु कृतम्। अहम् अपि अनुकूलनीयः अस्मि। उमरगामे कतिपयदिनानि यावत् तिष्ठति। सितम्बर मासस्य प्रारब्ध परमजी भवतः समर्पितः। मम भद्रं कुरु। अत एव अहम् अस्य मासिकं परम निवेदनस्य बहु प्रचारं करिष्यामि। अस्मिन् मासे सत्कार्य करिष्यामि। P3Y कर्मचारिणां सेवां करिष्यामि। तेषां प्रति च सद्व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं स्थापयिष्यामि। वर्तमानसमये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तं, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मां कुरु। मम सितम्बर मासः P3Y शक्तिसह श्रेष्ठं भवतु। आवश्यकतानुसारं रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल +91 81 60 71 1859 संपर्कं करिष्यति। पप्रवादसम् इच्छाः साकाराः भवन्ति। पकर्धनं मुद्रासु यस्मिन् भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्तु दास्यति। परमजी 1 लीटरं जलं वा 1 पुष्पं वा अर्पयिष्यति। पप्रवा 11 इच्छाः साकाराः भवन्ति एव अहं पकर मध्ये एकं नूतन व्यक्ति गुडलक पत्र कार्ड प्रदास्यामि। P3Y पुस्तकेभ्यः लाभस्य सूचनां दास्यामि। एकम् ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com भ्रमणं करिष्यति। मम अद्भुत P3Y अनुभवं वाट्सअप द्वारा 1-तः 2 मिनिट यावत् मध्ये लिखति। मम गृहे P3Y परम ज्ञान मैगजीन आदेशिष्यामि। इति मासिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।